निधिपतिगं हवामहे निधिपतिगं हवामहे वसो मम आहमजानि गर्भधामा त्वमजासि गर्भधं मा दृष्टुप्चाकतिया दृष्टुपन्त्या सह प्रेषक्तुषडीः काकुप्सूचिभिः सम्यन्तुवा चाश्चादुष्पादास्त्रिपादा चाश्चाखट्पादाः कक्षन्दा चाश्चादक्षन्दाः सूचिभिः सम्यन्तुवा सह सोमाः सह छन्दस आकृताः सह प्रामाणिकायाः सप्तदैव्याः पूर्वेक्षां पन्था मानुदृश्यधीरा अन्वालेभिरेरथ्यो नारसमिन्ना ॐ तज्जाग्रतौ दूरामुदैवं तादो सुतया तथैवै दूरङ्गामं ज्योतिभां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु कर्मण्यापसो मनीखिलो लग्ये क्रवन्ति विदधे सुधीराः जगपूर्वं लक्षमन्ताः प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु विद्यानमुदते ज्योतियन्तरामृतं प्रजासु समान्नरिते किञ्चनकल्मक्रियते तन्मे मनः शिवसङ्कल्पमस्तु भूतं भुवनं हविषपरिगृहीतमृतेन सर्वं तेन यज्ञस्तायते सप्ताहोता तन्मे मनः शिवसङ्कल्पमस्तु सामजोगं कीर्तसमे प्रतिष्ठिता रथनाभाविवाराः दशम्योद्यतकं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु शुभारतीर्समानिवजन्मानुष्यान्ने नीयते सुभिरवा प्रतिष्ठं जातिष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः जजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दानां मृत्योर्मुक्षीयमामृतात् साहतरापातं सभूमिगं सर्वादुष्कृतवात् साङ्गुलं पुरुख एवेदगं सर्वं यद्भूत दक्षाभाव्यं वा उतामृतबुद्धि साधं जदन्ने नातिरोहति एतावानस्य महिमातौ च यौ च पूर्वः पादौ विश्वाभूतानि निपादस्यामृतं देवी त्रिपादोदयतुर्भः पादु श्रेया भवत्पुनः तदौ विकमं विकरां वत्सासनानसने तदौ विराडजायत विराजो अधिपूर्वः सजातु अद्यर्ष्यतपश्चात् भूमिमठो पुरः समालिक्या सर्वाहुता प्रेखादाज्यं पाशोश्चाचकरे वायव्यानारण्या ग्राम्याश्चादे तसमालिक्या सर्वाहुता सामानि नीरे छन्दा गुंसिनीरे तस्मात् अजायत तस्मात् अजायन्त
जे केचो भयादतः गावो हसनीरे तस्मात् जात अजावयः सन्तज्ञं वराहि प्रोक्षं पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या विघयिष्यते चतुरुखं व्यदधुः विहाय व्यकल्पयन् मुखं किमस्यासीत् किं बाहुः किमरूपाद उच्यते ब्राह्मणौ स्यमुखमासीत् बाहुराजन्यः कृतः गुरुतस्य जनवैश्यः पतिभ्यागं सूत्रौ अजायत चन्द्रमा सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखान्तगनिरजायत नाभ्या आसीदन्तारिक्षगं शिष्णो द्यौः समावर्तत पदिभ्यां भौमिद्य